आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्त्वमवृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी स्वाहा ॐ उपैतु माम् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे स्वाहा ॐ क्षुद्विवासामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वाण्निर्णुत मे गृहात् स्वाहा ॐ गन्धद्वारान् दुराधर्षान्नित्यपुष्टाङ्गरेशिनीम् ईश्वरीम् सर्वभूतानाम् तामिहो बह्वये श्रियम् स्वाहा ॐ मनसः काममाकूतिम् वाचः सत्यमशीमहि पशूनाम् रूपमन्नस्य मयश्री श्रयताम् यशः स्वाहा